राजस्थान विधानसभार्थम् अद्य प्रातः 7:00 सायं 6:00 यावत् 99,100 जायमानं भवेत् मतदानम्। निष्पक्षाय शान्तिसमन्विताय च निर्वाचनायोगपक्षतः पुष्टः प्रबन्धः कृतः अस्ति। अशोक गहलोत, वसुंधरा राजे, राज्यवर्धन सिंह राठौड़ इत्येतान् समेत्य अनेकनेतॄणां भाग्यं स्याद् विनिर्णीयमानमद्य। प्रधानमंत्री नरेंद्र मोदी अद्य बेंगलुरु नगरे हिंदुस्तान एरोनॉटिक्स इत्यस्य निर्माणस्थलस्य कुर्यात्। अद्य यात्रां तेजस इति विमान विनिर्माणं समेत्य उत्पादनप्रक्रिया सौविध्यानां सकलानां समीक्षामपि कुर्यात् असौ। भाजपा इत्येतस्य दलस्य निर्वाचनपरं तेलंगानाभियानं तीव्रतरम्। अद्य प्रधानमंत्री मोदी, अमितशाहः, राजनाथसिंहः, जेपी नड्डा च कुर्युः तत्र विशेषप्रचारणं स्वदलीयम्। बीआरएस कांग्रेस इत्येतयोः दलयोः अपि नेतॄणां दृश्यमानं स्यात् विशेषप्रचारसमायोजनम्। सिल्क्यारा सुरंगायां बद्धानां श्रमवीराणां निष्कासनार्थं प्रयासाः यथासम्भवं प्रवर्तमानाः। प्रधानमन्त्रिणा नरेंद्र मोदिना एतस्मिन् विषये सर्वं वीक्ष्यते। मुख्यमंत्री धामी इत्यसौ उक्तवान्, अन्तिमे हि चरणे अस्ति साहाय्योद्धाराभियानमेतत्। बन्धकानां प्रथमचरणगत निर्मुक्तिप्रक्रियया सह इस्राएल हमास इत्येतयोः मध्ये 4 दिवसीयः संघर्षविरामकालः आरब्धः। प्रधानमंत्री नेतन्याहू इत्यसौ अवदत्, सर्वेषामेव बन्धकानां निर्मुक्त्यर्थं वयं प्रतिबद्धाः इति। लक्ष्यवेधकः अनीश भानवाला इत्यसौ सृष्टवान् अभिनवेतिहासम्। लक्ष्यवेधक्रीडायाः विश्वचषक प्रतियोगितायाः अन्तिमस्पर्धायां भारताय प्रापितवान् असौ प्रथमं पदकम्। 25 मीटर मित निरन्तरगोलिका प्रहारपरायां क्रीडायाम् अनीशः अवाप्तवान् तृतीयं स्थानम्। अभिवादये, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य बेंगलुरु नगरे हिंदुस्तान एरोनॉटिक्स लिमिटेड इत्यत्र गच्छेत्। प्रधानमंत्री नरेंद्र मोदी तत्र तेजस विमानं समेत्य तत्रत्योत्पादनसौविध्यानां निर्माणकार्याणां च समीक्षणम् अपि कुर्यात्। प्रधानमंत्री नरेंद्र मोदी रक्षोत्पादानां स्वदेशीयोत्पादने पूर्वतः एव बलं ख्यापितवान्। अनेकधा प्रधानमन्त्रिणा उक्तमपि अस्ति यत् भाजपा प्रशासनेन भारते एव रक्षोपकरणानाम् उत्पादनं निर्यातक्रमः च सर्वदा संवर्धितम् अस्ति इति। अद्य राजस्थान विधानसभार्थं मतदानम् आयोज्यमानमस्ति। तत्र राजस्थाने प्रातः 7:00 सायं 6:00 यावत् मतदानस्य समयः विनिर्धारितः अस्ति। विधानसभायाः 200 आसनेषु 99 आसनेषु अद्य प्रत्याशीनां भाग्यनिर्णयः भवेत्। प्रदेशे 25,05,500,000 मतदातारः 63,800,000 प्रत्याशीनां भाग्यस्य निर्णयं कुर्युः। शान्तिपूर्ण निष्पक्ष मतदानाय आहत्य 39,152,000 मतदानकेन्द्राणि स्थापितानि सन्ति। भारतनिर्वाचनायोगस्य निर्देशानुसारम् 80 वर्षाधिकानां वरिष्ठनागरिकाणां कृते 40% अधिकानां दिव्यांगश्रेण्याः विशेषयोग्यमतदातॄणां कृते अपि प्रदेशे प्रथमवारं विधानसभानिर्वाचनेषु गृहे एव मतदानव्यवस्था कृता अस्ति। तेलंगाना राज्ये विधानसभा निर्वाचनाय प्रचारकार्यं तीव्रीभूतम् अस्ति। भारतीय जनता पार्टी इति दलपक्षतः निर्वाचनप्रचारे प्रधानमंत्री नरेंद्र मोदी अद्य कामारेड्डी महेश्वरम् इत्यत्र निर्वाचनजनसभाः कुर्यात्। तत्रैव गृहमन्त्री अमितशाहः अद्य नालागोण्डा, हैदराबाद इत्यत्र मार्गप्रदर्शनयात्राः कुर्यात्। अमितशाहः अद्य प्रातः हैदराबाद नगरे पत्रकारवार्तामपि सम्बोधयेत्। भाजपा दलाध्यक्षः जेपी नड्डा सूर्यपेटस्य हुजूरनगरे जनसभां सम्बोधयेत्। एतदतिरिक्तं सः हैदराबादस्य सिकन्दराबादे, मुर्शिदाबादे च मार्गप्रदर्शनयात्राम् अपि कुर्यात्। सिल्क्यारा सुरंगायां बद्धानां श्रमवीराणां निष्कासनार्थं प्रयासाः यथासम्भवं प्रवर्तमानाः सन्ति। प्रधानमन्त्रिणा नरेंद्र मोदिना अपि एतस्मिन् विषये सर्वं वीक्षमाणमस्ति। मुख्यमंत्री धामी इत्यसौ उक्तवान् यत् अन्तिमे हि चरणे साहाय्योद्धाराभियानमस्ति इति। एतदतिरिक्तं केन्द्रीयमार्गपरिवहन राजमार्ग राज्यमन्त्री जनरल वी.के. सिंहः अनारतं घटनास्थले स्थितेः निरीक्षणमपि करोति।
केन्द्रगतं मोदीप्रशासनं निर्यातस्य प्रवर्धनार्थं यत्किमपि कार्यजातं विहितवत् तत् सर्वथा जनसमक्षं समायाति। अत एव गतेषु 5 वर्षेषु तावत् जगतः 10 देशेषु भारतस्य निर्यातक्रमः निरन्तरं वर्धितः आकलितः अस्ति। वाणिज्योद्योगसङ्घस्य प्रतिवेदनानुसारम् एते देशाः भारतस्य साम्प्रतिक निर्यातकेन्द्रत्वेन उद्भवन्ति। वैश्विकार्थिकमन्दतायाः मध्ये अपि एतैः देशैः सह भारतस्य वाणिज्यगतः सम्बन्धः उच्चस्तरीयां माध्यपरां वृद्धिम् अवाप्नोत् इति विशेषः। निर्यातकेन्द्रत्वेन द्रुतगत्या वर्धमानाः 10 देशाः टोगो, नीदरलैंड्स, ब्राजील, इस्राइल, इंडोनेशिया, तुर्की, ऑस्ट्रेलिया, दक्षिण अफ्रीका, सऊदी अरब, बेल्जियम इत्येतैः सन्ति। भविष्ये अपि एतैः देशैः सह वाणिज्यपरस्य सम्बन्धस्य वर्धनसम्भावना अस्ति। एतत् सर्वं समेत्य वाणिज्योद्योगसङ्घीये प्रतिवेदने निर्यातमालक्ष्य इतोपि संवर्धनाय केचन परामर्शाः अपि प्रदत्तं गताः। एतदनुसारं व्यापकवाणिज्यगतसहमतिभिः धनव्ययस्य न्यूनीकरणोपायैः विद्युद्भूमिगतनियमपरिष्कारैः च अग्रिमेषु 7 वर्षेषु भारतस्य समग्रमपि निर्याताकलनं $2 भवेत् इति। थाईलैंड देशस्य राजधान्यां बैंकॉक नगर्याम् ऐषमः विश्व हिंदू महासम्मेलनस्य आयोजनं ह्यः प्रभृति जायमानम् अस्ति। एतस्य हिंदू महासम्मेलनस्य उद्घाटनं राष्ट्रीय स्वयंसेवक संघस्य प्रमुखः मोहन भागवतः कृतवान्। दिवसत्रयीयस्य एतस्य आयोजनस्य उद्घाटनसत्रे राष्ट्रीय स्वयंसेवक संघ प्रमुखः अवदत् यत् विश्वः एकः परिवारः अस्ति, वयं सर्वान् एव आर्यान् करिष्यामः इति। सः वदत् यत् जनाः भौतिकसुखस्य सर्वाणि साधनानि स्वायत्तीकर्तुं परस्परं युद्धं कुर्वन्ति इति। World is one family and we will make everybody Arya, that is culture. That word also is inadequate, but for the want of better word, I must say culture. Then there is second, Dhana Vijay. To acquire possession of all means of material happiness, people try to fight and dominate each other. विदेशमन्त्री डॉक्टर एस जयशंकरः ऑस्ट्रेलिया भारत नेतृत्व संवादस्य 6ठं संस्करणम् आभासीयमाध्यमेन सम्बोधितवान्। विदेशमन्त्री स्वसम्बोधने भारत ऑस्ट्रेलिया देशयोः सम्बन्धान् अधिकं दृढयितुं बलं दत्तवान्। सः अवदत् यत् अस्माकं दृढा सहभागिता समुद्रतलात् अन्तरिक्षं यावत् सुविस्तृता अस्ति इति। यत्र रक्षा, सुरक्षा, प्रौद्योगिकी, वाणिज्य, विज्ञान, प्रौद्योगिकी इत्यादीनि सर्वाणि सम्भाव्यक्षेत्राणि अथ च जनसम्बन्धविकासादयः अपि विषयाः समाहिताः सन्ति इति। Our engagements extend from sea to space, covering all possible areas such as defense and security, cyber and critical technology, trade and economic, science and technology and innovations, education and people-to-people ties. Even our bonds of cricket have strengthened further. Another driving force of our relationship is the convergence in our understanding of and approach to the geostrategic environment, particularly in our common Indo-Pacific region. विदेशमन्त्री अवदत् यत् ऑस्ट्रेलिया भारत नेतृत्वपरः संवादः द्वयोः देशयोः मध्ये दृढविश्वासं प्रतिबिम्बयति इति। सः प्रत्यपादयत् यत् संवादः एषः ऑस्ट्रेलिया देशेन सह भारतस्य बहुपक्षगतसम्बन्धस्य तीव्रतरविस्तारस्य प्रमाणभूतः इति। AILD has quite aptly used the phrase Bridges of Bharosa as one of its themes. In this complicated world, it is the bharosa or trust between like-minded partners such as India and Australia, along with others, that is helping us in our efforts to secure a free, open, peaceful and prosperous Indo-Pacific region along with a rules-based international order. As strong democracies and dynamic economies of the Indo-Pacific, we can make a difference through our cooperation on a practical, progressive and sustainable agenda. Together, that makes us a force for global good.
कतर न्यायालयेन अवाप्तमृत्युदण्डानां पूर्वभारतीयनौसैन्यकर्मिणां याचिका अभिस्वीकृता अस्ति। एषा याचना भारतप्रशासनपक्षतः आसीत्। एतस्मिन् प्रकरणे अग्रिमवादश्रवणं शीघ्रमेव भविष्यति। अवधेयास्पदमस्ति एतत् यत् भारतीयनौसेनायाः 8 पूर्वकर्मचारिणः गतवर्षे कतरदेशे निगडिताः आसन्। एतेभ्यः सर्वेभ्यः एतस्मिन् वर्षे अक्टोबर् मासस्य 26 दिनाङ्के कतरन्यायालयेन मृत्युदण्डः श्रावितः आसीत्। भारते इस्रायेलदेशस्य राजदूतः नावोर गिलोन इत्यसौ हमास इस्रायेल इत्येतयोः मध्ये 4 दिवसानां युद्धविरामविषये उक्तवान् यत् एषः केवलं रणनीतिपरः विरामः अस्ति इति। सः उक्तवान् यत् हमास इत्येतस्य आतङ्किगुल्मस्य पूर्णतया नाशः एव इस्रायेलदेशस्य लक्ष्यम् अस्ति इति। We don't want a ceasefire. We want to eliminate Hamas. If we do a ceasefire, Hamas will not be eliminated. If we do a ceasefire, the hostages, the rest of the hostages will not be released. We are determined to go back. We said it very clearly. We are doing now a tactical pause because that was the demand of Hamas to release women and 50 women and children. We are intending of going back and finishing what we promised to finish. And these are two tasks, as I said in the beginning. इस्रायेल हमास इत्येतयोः संघर्षस्य अवधौ बद्धेषु विभिन्नदेशीयनागरिकेषु 50 जनानां मुक्तेः प्रक्रिया आरब्धा। 4 दिवसानां संघर्षविरामस्य प्रथमे दिवसे हमास आतङ्किभिः इस्रायेलदेशस्य 13 बन्धकाः निर्मुक्ताः। गाजासीम्नि इस्रायेलसेना इजिप्टदेशीयमार्गेण एतान् स्वीकृत्य विमानेन गमिष्यति। इतः पूर्वं थाईलैण्डदेशस्य प्रधानमन्त्री उक्तवान् यत् हमास इत्येतेन थाईलैण्डदेशस्य 12 नागरिकाः अपि निर्मुक्ताः सन्ति इति। हमास आतङ्किभिः बद्धजनेषु इस्रायेलदेशेन सह संयुक्तराज्य अमेरिका, थाईलैण्ड, जर्मनी, अर्जेण्टीना, ब्रिटेन, फ्रांस, नीदरलैण्ड्स, पुर्तगाल इत्येषां देशानां नागरिकाः सम्मिलिताः सन्ति। तत्रैव इस्रायेलदेशस्य कारावासात् पैलेस्टैन्देशस्य 49 बन्दिनः वेस्ट बैंक इत्यत्र निर्मुक्ताः अपि। एतेषु बन्दिषु 24 महिलाः, 15 युवानः अपि सन्ति। युव भुशुण्डिप्रहारलक्ष्यभेदकः अनीश भानवाला इत्यसौ भुशुण्डिपरायाः लक्ष्यभेदक्रीडायाः विश्वचषकप्रतियोगितायां कांस्यपदकं विजितवान्। अनीशः 25 मीटर् मित द्रुततर भुशुण्डिप्रहारस्पर्धायाः अन्तिमचक्रे तृतीयस्थानं लब्ध्वा कांस्यपदकं जितवान्। प्रतियोगितायाः एतस्मिन् संस्करणे भारतस्य आदिमं पदकम् एतत्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।